वानर आह अतोऽहम्ब्रवीमि स्वार्थमुत्सृज्य योदम्भि इति दिग्धिङ्मूर्ख यत् स्त्रियः अर्थे एतत् कार्यम् अनुष्ठातुमारब्धं न हि स्त्रीणां कथञ्चित् विश्वासम् उपगच्छेत् उक्तञ्च यदर्थे स्वकुलं त्यक्तम् जीवितार्धं च हारितं सा मां त्यजति निःस्नेह कः स्त्रीणां विश्वसेन्नरः मकर आह कथमेतत् वानरः ब्राह्मणब्राह्मणी कथां कथयति अस्ति कस्मिंश्चित् अधिष्ठाने कोऽपि ब्राह्मणः तस्य च भार्या प्राणेभ्योपि अतिप्रिया आसीत् ಸಾಪಿ ಸಾತಿ ಕುಟುಂಬೇನ ಸಹ ಕಲಹಂ ಕುರ್ವಾ ನ ವಿಶ್ರಾಮ ಸೋಪಿ ಬ್ರಾಹ್ಮಣ ಕಲಹಂ ಅಸಹಮ ಭಾರ್ಯಾವಾತ್ಸಲ್ಯಾತ್ ಸ್ವಕುಟುಂಬಂ ಪರಿತ್ಯಜ್ಯ ಬ್ರಾಹ್ಮಣ್ಯಾಹ ದೇಶರಂ ಗಟವೀ ಮಧ್ಯೆ ಬ್ರಾಹ್ಮಣೀ ಅವದತ್ ಆರ್ಯಪುತ್ರ ತೃಷ್ಣ ಮಾಂ ಬಾಧತೆ ತದುಕ ಕ್ವಾನ್ವೇಷಯ

ततः कस्यचिन्नगरस्य प्रदेशे पुष्पवाटिकां प्रविश्य ब्राह्मणो भार्याम् अवदत् भद्रे यावदहं भोजनं गृहीत्वा समागच्छामि तावदत्र त्वया स्थातव्यम् इत्यभिधाय नगरमध्ये जगाम तस्यां पुष्पवाटिकायाम् पङ्गुः अरघट्टं खेलयन् दिव्यगिरा गीतं गायति स्म ಕುಸುಮೇಶುಣ ಆರ್ದಿತ ಬ್ರಾಹ್ಮಣೀ ತತ್ಸಂ ಗತ್ ಅಬ್ರವೀತ್ ಭ್ರ ಯಂ ನ ಕಾಮಯಸೆ ತನ್ಮತ್ಸಕ್ತ ಸ್ತ್ರೀಹ್ಯಾ ತವ ಭವಿಷ್ಯತಿ. ಪಂಗುರಬ್ರವೀತ್ ಕಂವ್ಯಾಧಿಗ್ರಸ್ತ ಮರಿಷ್ಯಸಿ ಸಾಮನೋಕ್ ಅವಶ್ಯ ತ್ರಿ ಸಹ ಮಂಗ ಕರ್ತವ್ಯ ತತ್ ಶುತ್ ಸಥಿತರಂತರ ಸಾಬ್ರವೀತ್ ಇ ಪ್ರಭತಿ ಯಾವ್ಜೀವಂ ಮಯತ್ಮೇ ದ್ಞಾ ಭಾನ್ ಅಸ್ಮಿಸ್ಸ ಆಗ ಸೋಬ್ರವೀತ್ ಎಮಸ್ತು ಅಥ ಬ್ರಾಹ್ಮಣ ಭೋಜನ ಗೃಹೀತ್ ಸಗತ್ಯ ತಯ ಸಹ ಭೋಕ್ತ ಸಾಬ್ರವೀತ್ ಎಷ್ಟ ಪಂಗು ಬುಭುಕ್ಷಿ ತದೆತಾಸ್ಯಂತ ಗ್ರಾಂ ದೇಹಿ ತನು ಬ್ರಾಹ್ಮಣೀ ಅಬ್ರವೀತ್ ಬಾಹ್ಮಣ ಯಾ ತ್ವ ಗ್ರಮ ಗದಾ ಮಚನಸಹಾಯೋಸ್ तदेनं पंगुं गृहीत्वा गच्छावः पेटाभ्यंतरस्थम एनमह नयामि तथानुष्ठिते अन्यस्मिन् दिने कूपोपकंठे तया च तयाच कूपान्तः पातितः पंगुं पङ्गुं गृहीत्वा कस्मिंश्चिन्नगरे प्रविष्टा तत्र शुल्कचौर्यरक्षानिमित्तं राजपुरुषैः ತನ್ ತನ್ಮಸ್ತಕಸ್ಥ ಪೇಟಾ ದೃಷ್ಟ ಬಲಾದ್ವ ರಾಜೀತ ರಾಜತಿ ತಾವತ್ತಂ ಪಂಗುಂ ದದರ್ಶ ತದ ರಾಜ ಕೋ ವೃತ್ತ ಸಾ ಬ್ರಾಹ್ಮಣೀ ಪೃಷ್ಟ ಸಾಬ್ರವೀತ್ ಮಮೈಷಾ ಭರ್ತ ವ್ಯಾಧಿ ದಾಯಾಹೈ ಉತ್ಪೀಡಿತ ಮನೆಹವ್ಯಾಕುತಮ್ಯಾ ಶಿರಸಿ ನಗರೆ ಆನೀತ

దేవా అనయా మమిద్ గృహీతమస్ ధర్మవత్స తాపయ రాజ్రవీత్ భద్రే యూ సం కిచిత్ గృహీతమస్తి తత్సమర్పయ సాహ దేవా మ్యాంచ గృహీతం బ్రాహ్మణ ఆహయన్మయా త్రివాచికం స్వజీవితం దేహీ అథ సా तथैव त्रिवाचिकमेव जीवितार्थं मया दत्तम् इति जल्पन्ति प्राणैर्विमुक्ता ततः स विस्मयं राजाब्रवीत् किमेतत् इति ब्राह्मणेनापि पूर्ववृत्तान्तः तस्मै निवेदितः वानरमिकु साधु च इदम् उपाख्यानकं श्रूयते किं दद्यान्न किं स्त्रीभिरभ्यर्थितो नरः अनश्वा यत्र पर्वणि मुण्डितम् मकर आह कथमेतत् वानरः नन्दवररुचिकथां कथयति प्रख्यातबलपौरुषः राजसमूहैः नमस्कृतः शरच्छशाङ्ककिरणमिव निर्मलयशाः समुद्रपर्यन्तायाः पृथिव्याः भर्ता नन्दो नाम राजा अस्ति तस्य सर्वशास्त्रकोविदः वररुचिर्नाम सचिवः अस्ति एकदा वररुचेः जाया प्रणयकलहेन कुपिता सा च वल्लभेन अनेकप्रकारं परितोष्यमाणा अपि न प्रसीदति तदा वररुचिः अब्रवीत् भद्रे ಯ ಪ್ರಕಾರೇ ತುಷ್ಯಸಿ ತಂ ವದ ನಿಶ್ಚಿತ್ಯ ಕರೋ ತಿರಡಯ ಮದ್ಯೋ ನಿಪತಸಿ ತಿಮುಖಿ ಭಮ ತುಷಿ ಚವತ್ ಅಥ ನಂದ್ಯಾ ಪ್ರಸಾದಮ ಅಷ್ಯತಿ ನಂದ ಉನ್ ಭದ್ರೆ ತ್ मुहूर्तमपि न जीवामि पादयोः पतित्वा त्वां प्रसादयामि साब्रवीत् यदि खलीनं मुखे प्रक्षिप्य अहं तव पृष्ठे समारूह्य त्वां धावयामि धावितः त्वं यदि अश्ववत् ह्रेषसे तदा प्रसन्ना भवामि राज्ञापि तथैव अनुष्ठितम् अथ प्रभातसमये राज्ञः समीपे वररुचिरागतः तं च दृष्ट्वा राजा पृष्टवान् भो वररुचे कस्मिन् पर्वणि मुण्डितम् शिरस्त्वया सोऽब्रवीत् न किं दद्यान्न किं कुर्यात् स्त्रीभिरभ्यर्थितो नरः अनश्वा यत्र पर्वणि मुण्डितम् वानरः पुनराह तद्भोः दुष्टमकर त्वमपि नन्दवररुचिवत् स्त्रीवशः ततः तद्भणितेन त्वया मां प्रतिवधोपायप्रयासः प्रारब्धः परं स्ववाग्दोषेण एव प्रकटीकृतः अथवा साध्विदमुच्यते आत्मनोमुखदोषेण बध्यन्ते शुकसारिकाः बकास्तत्र न बध्यन्ते मौनं सर्वार्थसाधनं सुगुप्तं रक्ष्यमाणोऽपि दर्शयन्दारुणं वपुः व्याघ्रचर्म प्रतिच्छन्नः वाकृतेरासभो हतः मकर आह कथमेतत् वानरः वाचालरासभकथां कथयति कस्मिंश्चित् नगरे शुद्धपटो नाम रजकः वसति स्म तस्य एकः गर्दभः आसीत् सः घासाभावात् दुर्बलः जातः अथ तेन रजकेन अटव्यां परिभ्रमता मृतव्याघ्रः दृष्टः चिन्तितश्च अहो शोभनम् आपतितम् अनेन व्याघ्रचर्मणा रासभं प्रतिच्छाद्य रात्रौ यवक्षेत्रेषु प्रेषयामि क्षेत्रपालाः एनं व्याघ्रम् इति मत्वा न दूरीकरिष्यन्ति तथानुष्ठिते रासभः रात्रौ यथेच्छया यवभक्षणं करोति प्रत्यूषे रजकः तं स्वाश्रयं नयति एवं गच्छता कालेन सः रासभः पीवरतनुः जातः अथ अन्यस्मिन् अहनि मदोद्धतः सः दूरात् रासभीशब्दम् अशृणोत् तत् श्रुत्वा स्वयमपि शब्दं, शब्दं कर्तुम् आरब्धः अथ तैः क्षेत्रपालैः रासभः अयं व्याघ्रचर्मप्रतिच्छन्नः इति ज्ञात्वा

एवं तद्वज्रपातसदृशवचनम् आकर्ण्य अतीवव्याकुलितहृदयः प्रलपितम् एवं चकार अहो किमिदं सञ्जातं मे मन्दभाग्यस्य उक्तञ्च माता यस्य गृहे नास्ति भार्या च प्रियवादिनी अरण्यं तेन गन्तव्यं यथारण्यं तथा गृहं तन्मित्र क्षम्यताम् यन्मया ते अपराधः कृतः सम्प्रति अहं तु स्त्रीवियोगात् वैश्वानरप्रवेशं करिष्यामि तच्छ्रुत्वा वानरः प्रहसन् उवाच भोः ज्ञातं मया प्रथममेव यत् स्त्रीवशः स्त्रीजितश्च साम्प्रतं च प्रत्ययः सञ्जातः तन्मूढ आनन्देऽपि जाते त्वं विषादं गतः तादृग्भार्यायाम् मृतायाम् उत्सवः कर्तुं युज्यते उक्तम् च यतः या भार्या दुष्टचरित्रा सततं कलहप्रिया भार्यारूपेण साज्ञेया विदग्धैर्दारुणाजरा तस्मात् सर्वप्रयत्नेन नामापि परिवर्जयेत् स्त्रीणामिह हि सर्वासां य इच्छेत्सुखमात्मनः यदन्तस्तं न जिह्वायाम् यज्जिह्वायां न तद्बहिः यद्बहिस्तन्न कुर्वन्ति विचित्रचरितास्त्रियः मकर आह भो अस्तु एतत् परं किं करोमि मम अनर्थद्वयम् एतत् सञ्जातम् एकस्तावत् गृहभङ्गः अपरः त्वद्विधेन मित्रेण सह चित्तविश्लेषः अथवा भवत्येवं दैवयोगात् उक्तम् च यतः यादृशम् मम पाण्डित्यम् तादृशम् द्विगुणं तव नाभोज्जारो न ना भर्ता च किं निरीक्षसिनग्निके वानर आह कथमेतत् मकरः हालिकवधू शुगालिकावञ्चककथाम् अब्रवीत् कस्मिंश्चित् अधिष्ठाने हालिकदम्पती वसतः स्म पत्युः वृद्धाभावात् सदैव सा परपुरुषान् अन्वेषमाणा परिभ्रमति अथ कदाचित् कश्चित् धूर्तः तां दृष्ट्वा एकान्ते उक्तवान् सुभगे मृतभार्योऽहं त्वद्दर्शनेन कामपीडितश्च तद् मे रतिदक्षिणा सा अवदत् सुभगा यद्येवं तदस्ति मे पत्युः प्रभूतं धनं तद्धनमादाय आगच्छामि येन त्वया सह अन्यत्र गत्वा यथेच्छया रतिसुखमनुभविष्यामि सः अब्रवीत् रोचते मह्यमेतत् प्रत्यूषे अत्र शीघ्रमेव आगच्छतु शुभतरम् किञ्चिन्नगरम् गच्छावः सापि रात्रौ प्रसुप्ते भर्तरि सर्वं वित्तमादाय प्रत्यूषसमये पूर्वसूचितस्थानं गतवती धूर्तः तामग्रे विधाय दक्षिणां दिशमाश्रित्य सत्वरं प्रस्थितः यदा तौ गच्छन्तौ आस्ताम् तदा अग्रतः नदी समुपस्थिता नदीं दृष्ट्वा धूर्तः चिन्तितवान् किमहम् अनया यौवनप्रान्ते वर्तमानया करिष्यामि तत् केवलम् अस्याः वित्तमादाय गच्छामि इति निश्चित्य तामुवाच प्रिये दुस्तरेयं महानदी तदहं धनमात्रं गृहीत्वा गच्छामि ततः त्वाम् एकाकिनीं स्वपृष्ठमारोप्य सुखेन तारयिष्यामि सा एवं इत्युक्त्वा धनं तस्मै समर्पितवती सः पुनः अवदत् भद्रे व्रजसि तथानुष्ठिते समर्पय वित्तं वस्त्रयुगलं चादाय यथा चिन्तितदिशं गतः सा हस्तद्वयं कण्ठे निधाय सोद्वेगा नदीतीरे यावत्तीष्टती ತಾವತ್ ಮಾಂಸಪಿಂಡೀತ್ ಕಾಚಿತ್ ಶೃಗಲಿ ತತ್ರಗತ ಆಗತ್ಯ ಯಾವತ್ ಪಶ್ಯತಿ ತೀತೀರೆ ಮಹಾನ್ ಮತ್ಸ್ಯ ಸಲೀಲಾ ನಿಷ್ಕ್ರಮ್ಯ ಬಹಿ ಸ್ಥಿತಿ ಆಸಿತ್ ಮತ್ಸ್ಯ ದೃಷ್ಟ್ಯ ತಂ ಗೃಹೀತ ಅತ್ರ ಆಕಾತೀರ್ಯ ಕೋಪಿ ಗೃಧ್ರ ಮಾಂಸಪ ಆಧಾ ಪುನಃ ಉತ್ಪತಿವನ್ मत्स्यः अपि शृगालिकां दृष्ट्वा नदीं प्राविशत् एतत् सर्वं दृष्ट्वा नग्निका नग्निकाहालिकपत्नी सस्मितम् अवदत् गृध्रेणापहृतं मांसं मत्स्योपि सलिलं गतः मत्स्यमांसपरिभ्रष्टे किं निरीक्षसि जम्बुकी तत् श्रुत्वा शृगालिका तामपि पतिधनचारपरिभ्रष्टां दृष्ट्वा सोपहासमाह

तं गृहात् निस्सारयितुम् उपायं चिन्तयन् उवाच अहो पश्यत मे दैवोपहतत्त्वं मित्रं ह्यमित्रतां ज्ञातम् अपरं मे प्रियामृता गृहमन्येन च व्याप्तं किमद्यापि भविष्यति अथवा साध्विदमुच्यते क्षतये प्रहाराणि पतन्त्यभीक्ष्णम् अन्नक्षये दीप्यति जाठराग्निः आपत्सु वैराणि समुद्भवन्ति वामे विधौ सर्वमिदं नराणां तत् किं करोमि किमनेन सह युद्धं करोमि किं वा नैव सम्बोध्य गृहात् निःसारयामि किं वा भेदं दानं वा करोमि अथवा अमुमेव वा वानरमित्रं पृच्छामि उक्तं च यः पृष्ट्वा कुरुते कार्यं प्रष्टव्यान् स्वहितान् गुरून् न तस्य जायते विघ्नः कस्मिंश्चिदपि कर्मणि एवं सम्प्रधार्य भूयोऽपि तमेव कपिम् अपृच्छत् भो मित्र पश्य मे मन्दभाग्यतां यत् गृहमपि मे बलवत्तरेण मकरेण रुद्धं तदहं त्वां प्रष्टुम् अभ्यागतः कथय किं करोमि सामादीनाम् उपायानां मध्ये कस्यात्र विषयः सः आह भोः कृतघ्न पापचारिन् मया निषिद्धोऽपि किं भूयः माम् अनुसरसि नाहं तव मूर्खस्य उपदेशमपि दास्यामि तच्छ्रुत्वा मकरः प्राह भो मित्र सापराधस्य मे पूर्वस्नेहम् अनुस्मृत्य हितोपदेशं देहि वानर आह नाहं ते कथयिष्यामि भार्यावाक्येन भवता अहं समुद्रे प्रक्षेतुं नीतः तदेवं न युक्तं यद्यपि भार्या सर्वलोकादपि वल्लभा भवति तथापि न मित्राणि बान्धवाश्च भार्यावाक्येन समुद्रे प्रक्षिप्यन्ते तन्मूर्ख तव नाशः प्रागेव निवेदित आसीत् यतः सतां वचनमादिष्टं मदेन न करोति यः सविनाशमवाप्नोति घण्टोष्ट्र इव सत्वरं मकर आह कथमेतत् वानरः घण्टोष्ट्रकथाम् अब्रवीत् कस्मिँश्चित् अधिष्ठाने उज्ज्वलको नाम रथकारः वसति स्म स च दारिद्र्योपहतः तत् किं मदीयेन रथकारत्वेन प्रयोजनम् इति चिन्तयित्वा देशान् निष्क्रान्तः यावत् किञ्चिद्वनं गच्छति तावत् वनमध्ये सूर्यास्तमानवेलायां स्वस्थानभ्रष्टा प्रसववेदनया पीड्यमानाम् उष्ट्रीम् अपश्यत् स च दासेरकयुक्ताम् उष्ट्रीं गृहीत्वा स्वस्थानाभिमुखः प्रस्थितः तस्य गृहे अहर्निशं पल्लवभक्षणप्रभावात् पीवरतनुरुष्ट्री सञ्जाता दासेरकः अपि महानुष्ट्रः सञ्जातः रथकारेण वल्लभत्वात् दासेरकग्रीवायां महती घण्टा प्रतिबद्धा गच्छति काले तस्य समीपे महत् उष्ट्रयूथं सञ्जातं ततः रथकारः नित्यम् उष्ट्रीकरभव्यापारं कुर्वन् सुखेन तिष्ठति अथ ते दासेरकाः

वनं प्रविष्टः स तु पुनः प्रतिदिवसमिव पृष्ठे क्रीडां कुर्वन् वल्लीश्चरन् यावत् तिष्ठति तावदन्ये दासेरकाः पानीयं पीत्वा स्वगृहे गताः ततः सः वनात् निष्क्रम्य यावद् दिशः अवलोकयति तावन्नमार्गं पश्यति वेत्ति वा ಯೂಥ್ರಷ್ಟೋ ಮಂದಂ ಬೃಹತ್ ಶಬ್ನ್ ಯಾವತ್ ಕದ್ದೂರ ಗಾವತ್ ಶನು ಸಿಂಹ ಕ್ರಮ ಕೃತ್ಯ ನಿಭೃತಗ್ರೆ ವ್ಯವಸ್ಥಿ ತಾವದಷ್ಟ್ರ ಸಮೀಪಗಾವತ್ ಸಿಂಹೇನ ಝಂಪಯ್ ಗ್ರೀವಾ ಗೃಹೀತ್ ಮಾರಿತಶ್ಚ वानर आह अतोऽहं ब्रवीमि सतां वचनमादिष्टम् इति अथ तच्छ्रुत्वा मकरः प्राह भद्रा प्राहुः साप्तपदं मैत्रं जनाः शास्त्रविचक्षणाः मित्रतां च पुरस्कृत्य किञ्चिद्वक्ष्यामि तच्छृणु उपदेशप्रदातॄणां नराणां हितमिच्छतां परस्मिन्निह लोके च व्यसनं नोपपद्यते तत्सर्वथा कृतघ्नस्यापि मे कुरुप्रसादम् उपदेशप्रदानेन तदाकर्ण्य वानर आह भद्रा यद्येवं तर्हि तत्र गत्वा सह युद्धं कुरु उक्तं च हतस्त्वं प्राप्स्यसि स्वर्गं जीवन् गृहमथो यशः युध्यमानस्य ते भावि गुणद्वयमनुत्तमम् उत्तमं प्रणिपातेन शूरं भेदेन योजयेत् नीचमल्पप्रदानेन समशक् सः चतुरकशृगालकथाम् कस्मिंश्चित् वनोद्देशे महाचतुरको नाम शृगालः आसीत् तेन कदाचिदरण्ये स्वयं मृतो गजः प्राप्तः परन्तु गजस्य कठिनां त्वचं भेतुं न शक्नोति तदा कश्चित् सिंहः इतश्चेतश्च परिभ्रमन् तत्रैव आगतवान् समागतं सिंहं दृष्ट्वा सः बद्धाञ्जलिः क्षिरः क्षितितले संस्थाप्य सविनयमुवाच स्वामिन् तव सेवकोऽहं त्वदर्थं गजमिमं रक्षामि तदेनं भक्षयतु स्वामी तं प्रणतं दृष्ट्वा सिंहः प्राह

नूनम् शूरोऽयम् न खलु भेदम् विना साध्यो भविष्यति उक्तञ्च न यत्र शक्यते कर्तुम् प्रयोक्तव्यः यतः स एवं विचिन्त्य गर्वादुन्नतकण्ठरः ससम्भ्रममुवाच माम कथमत्र भवान् मृत्युमुखे प्रविष्टः एषः गजः सिंहेन व्यापादितः स च मां रक्षणे नियुज्य नद्यां स्नानार्थं गतः गमनसमये सः उक्तवान् यदि कश्चित् व्याघ्रः समायाति तर्हि मां सुगुप्तं सूचयतु यतः पूर्वं व्याघ्रेणैकेन मया व्यापादितो गजः भक्षितः अतः वनमिदं निर्व्याघ्रं कर्तव्यं तत् भीतः व्याघ्रः आह

कुभुक्षितः इव दृश्यसे मम अतिथिरसि एषः गजः सिंहेन हतः अहम् अस्य रक्षकः तथापि यावत् सिंहः न समायाति तावदस्य गजस्य मांसं भक्षयित्वा द्रुततरं गच्छ द्वीपी आह माम यद्येवं न मे मांसभक्षणेन प्रयोजनं यतः जीवन्नरो भद्रशतानि पश्यति शृगाला आह भोः अधीरा विश्रब्धौ भूत्वा भक्षय तस्य आगमनमहं दूरतः निवेदयिष्यामि तथानुष्ठिते द्वीपिना भिन्नां त्वचं विज्ञाय शृगालेन अभिहितं भोः भगिनीसुता गम्यतां सिंहः समायाति तत् श्रुत्वा चित्रको दूरं प्रनष्टः अथ यावत् सः तद्भेदकृतद्वारेण किञ्चित् मांसं भक्षयति तावत् अतिकुपितः अपरः शृगालः आगतः तम् आत्मतुल्यपराक्रमं दृष्ट्वा उत्तमं प्रणिपातेन शूरं भेदेन योजयेत् नीचमल्पप्रदानेन समशक्तिं पराक्रमैः इति श्लोकम् अपठत् ततश्च तदभिमुखं गत्वा दंष्ट्राभीतं विदार्य सः यथा पलायनं कुर्यात् तथा कृतवान् अनन्तरं सुखेन चिरकालं गजमांसभक्षणं कृतवान् वानर आह एवं त्वमपि तं रिपुं स्वजातीयं युद्धेन परिभूय दिगन्तभाजं कुरु नो चेत् पश्चात् बद्धमूलात् तस्मात् त्वमपि विनाशम् अवाप्स्यसि उक्तं च यतः सम्भाव्यं गोषु सम्पन्नं सम्भाव्यं ब्राह्मणे तपः सम्भाव्यं स्त्रीषु चापल्यं सम्भाव्यं जातितोभयं सुभिक्षाणि विचित्राणि शिथिलाः पौरयोषितः एको दोषो विदेशस्य अस्ति कस्मिंश्चित् अधिष्ठाने चित्राङ्गो नाम सारमेयः तत्र च चिरकालं दुर्भिक्षं पतितम् अन्नाभावात् सारमेयादयः विनाशकालं प्राप्तवन्तः अथ चित्राङ्गः क्षुत्क्षामकण्ठः देशान्तरं गतः तत्र च कस्मिंश्चित् गृहे आहारपदार्थानां रक्षणे गृहिणी अनवधाना उदासीना च आसीत् चित्राङ्गः प्रतिदिनं तद्गृहं प्रविश्य विविधानि अन्नानि भक्षयित्वा तृप्तः भवति

अथासौ देशान्तरात् समायातः स्वजनैः पृष्टः भोः चित्राङ्ग कथय अस्माकं देशान्तरवार्ताम् कीदृग्देशः कः आहारः कश्च व्यवहारः तत्र स आह किं कथ्यते विदेशस्य स्वरूपविषये सुभिक्षाणि विचित्राणि शिथिलाः पौरयोषितः एको दोषो विदेशस्य स्वजातिर्यद्विरुध्यते सोऽपि मकरः तदुपदेशं श्रुत्वा कृतमरणनिश्चयः वानरम् अनुज्ञाप्य स्वाश्रयं गतः तत्र च तेन स्वगृहप्रविष्टेन आततायिना सह विग्रहं कृत्वा दृढसत्त्वावष्टं भाच्य तं व्यापाद्य स्वाश्रयं च लब्ध्वा सुखेन चिरकालमतिष्ठत् साध्विदमुच्यते अकृत्वा पौरुषम्या श्रीः किं तयापि सुभोग्यया जरद्गवः समश्नाति दैवादुपागतन्त्रणम् इति श्रीविष्णुशर्मविरचिते पञ्चतन्त्रे लब्धप्रणाशं नाम चतुर्थं तन्त्रम्